संस्कृत एंटायर द्वादशः पाठः पूज्य विनोबा भावे महोदय। स्वातंत्र्य प्राप्त्यनन्तरं कृषिप्रधाने भारतवर्षे क्षेत्रहीन कृषिकेभ्यः कृषिकर्मणि क्षेत्रभूमिः दातव्या इति मत्वा पद्भ्याम् एव यात्रां चकार पूज्य विनोबा भावे महाशयः भूमिदानं च प्रार्थयामास। कृषीवल दुःख दुःखितस्य अस्य अनया अपूर्वकल्पनया समाक्रान्तं भारतवर्षम्। तदर्थं सः भारतवर्षे सर्वप्रदेशेषु पदयात्राम् आरेभे। स्थाने स्थाने भूदानार्थं प्रार्थनां चकार क्षेत्रहीनानां कृषीवलानां कृते। बहवः भूमिसम्पन्नाः जनाः पूज्य भावे महोदयस्य इमां प्रार्थनां शुश्रुवुः, तस्मै भूखण्डांश्च ददुः। यत्र यत्र महापुरुषः अयं भारतीयानां दुःखं दृष्टवान् तत्र तत्र तेषां पीडां निवारयामास। जनानां मार्गदर्शनार्थं ज्ञानप्रसारार्थं च पूज्य विनोबा महाशयः स्वजीवितम् अर्पयामास। महात्मनो गांधी महाशयस्य एकतमः शिष्यः आसीत् भावे महाशयः। भारतीयानाम् उत्कर्षाय नित्यं प्रायतत। अयं महापुरुषः आत्मनः सदाचरण कर्म योग निष्ठया परोपकार बुद्ध्या वक्तृत्वेन जनकल्याणधिया च 20तमे शतके अपि प्राचीनर्षि सदृशः आसीत्। विद्याभ्यासार्थं काशीक्षेत्रं जगामसः। तत्र संस्कृतभाषाम् अधीत्य सः साबरमती नद्याः तीरे महात्मनः गांधी महाशयस्य आश्रमं विनोबा इति नाम्ना प्रविवेश। तदनन्तरं कञ्चित् कालं वाई क्षेत्रे प्राचीन तत्त्वज्ञानग्रन्थाः भावे महाशयेन अधीताः। पवनार सत्याग्रहाश्रमस्य प्रमुखाचार्यपदं स्वीकृतम्। महात्मना गांधी महोदयेन प्रणीतानां तत्त्वानां प्रसारः अनेन सोत्साहं कृतः। 049तमे ख्रीस्ताब्दे महात्मना गांधी महाशयेन वैयक्तिक सत्याग्रहार्थं नियुक्तः असौ प्रथमः सत्याग्रही। भारतदेशस्य स्वातन्त्र्यप्राप्त्यनन्तरं स्वराज्यं सुराज्यं कर्तुं सः प्रायतत। धार्मिक सामाजिक राजकीय विषयेषु भारतीयेभ्यः ज्ञानदानं तेषाम् उन्नयनार्थं मार्गदर्शनं विनोबा महोदयस्य नित्यकर्म। सर्वेषाम् एव मानवानाम् उद्धारार्थं प्रयतमानः असौ 299तमे ख्रीस्ताब्दे प्रायोपवेशनेन ब्रह्मणि विलीनः।